सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात्। ॐ साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात्। ॐ शान्ति शान्ति। ॐ साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात्। मन्युरिन्द्रो मन्युरेवास देवो मन्युर्होता वरुणो जातवेदाः मन्युं विषयीलदे मानुषीर्यापाशिनो मन्यो तपसा सजोषा अभिः मन्यो तवसस्तवीयान् तपसा युजाङ्गिमित्रोणो अमित्रः वृक्षः विस्यः च विश्वासूर्यावरात्पन्नः तमिहिमन्यो अभिगोत्य जास्वयम्बूर्धामो अभिमातिशाः विश्वजर्षनिस्रहुरिसः वानस्मांसोजप्तुतनासुरैः अभागस्तन्नवपरेतो अस्मितवक्त्रत्वा तविषस्य प्रचेतः तन्त्वा मन्यो अत्रदुर्जिहिराहं साधनोर्बलदेया यमेः अयन्ते स्वमे हिर्वां पजेदिनस्तहुरे विश्वरायः जयगजितो येगो बहूनामधिवन्यं विशंजिरये संशिरादि अग्रत्वरत्वया युजावयं विध्यवन्तं घोषो विजयाय कुर्महे विजयेशगुरुन्द्रिमानोद्रभो स्वागो मन्योदिपापवेह प्रियन्ते नामस्तहुरे गृणीमति विद्वादपुष्टच्युता बभूथा आभूत्यासाय वज्रदायकसहो विपर्षविभूतौत्तारम् तत्त्वा नो मन्यो साधेज्येरिमादनस्य गुरुहूतसंसृजि संसृष्टन्दनमुभयं समाकृतमस्माशान्तिरश्वशान्ति पुरुषशान्ति ब्रह्मशान्ति ब्राह्मणशान्तिरेव शान्तिर्मे अस्तु शान्तिः तया वैगुं शान्त्या सर्वशान्त्या मह्यं दिवने चतुष्पदे शान्तिर्मे अस्तु शान्तिः। ॐ शान्ति शान्ति शान्तिः। सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। सन्त्वासिञ्जामि जुषा प्रजामाजुर्दनञ्च ॐ शान्ति शान्ति शान्तिः। आविर्गीर्भिर्षितो नभो नवाप्याजसारिवो वर्धमानः हिराष्ट्रोतृभ्यो महि गो बिल्वोदकस्नानानन्तरं भस्मोदकस्नानम्। शिवయ్య सिद्धिविनायक हे शुभदायक
देवा